पार्थप्रीत्यै पुनरपि मनागास्थितो हस्ति पुर्यां। शक्रप्रस्थं पुरमपि विभो संविधायागतो भूः भद्रां भद्रां भवदवरजां कौरवेणार्थ्यमानां त्वद्वाच तामहृतकुहनामस्करी शक्रसूनुः तत्र क्रुद्धं बलमनुनयन् प्रत्यगास्तेन सार्धं शक्रप्रस्थं प्रियसखमुदे सहायः तत्र क्रीडन्नपि च यमुनाकुलदृष्टां गृहीत्वा तां काळिन्दीं नगरमगमः काण्डवप्रीणिताग्निः भ्रातृत्रस्ताम् प्रणयविवसां देव पैतृष्वसेयीं राज्ञां मध्ये सपदि जहृषे मित्रविन्दामवन्तीं सत्यां गत्वा पुनरुदवहो नग्नजिन्नन्दनां ताम् बद्ध्वा सप्तापि च वृषवरान् सप्त भद्रां नाम प्रददुरथते देवसंतर्दनाद्याः तत्सोदर्याम्बरद भवतः सापि पैतृष्व पार्धाद्यैरप्यकृतलवनं तोयमात्राभिलक्ष्यं लक्षं चित्वा स परमवृथा लक्ष्मणां मद्रकन्याम् अष्टावेवं तव समभवन् वल्लभास्तत्र मध्ये शुश्रोधत्वं सुरपतिगिरा भौमदुश्चेष्टितानि स्मृतायातं पक्षिप्रवरमधिरूढस्त्वमगमो वहन्नङ्के भामामुपवनमिवा रातिनगरं विभिन्दन् दुर्गाणि त्रुटित पृतना श्रो शोणितरसैः पुरं तावत् शोणितपुरम् मुरस्त्वां पञ्चास्यो जलधिवनमध्यादुदपतत् स चक्रे चक्रेण प्रदलितशिरामङ्क्षु भवता चतुर्दं तैर्दन्तावलपतिभिरिन्धानसमरं रथाङ्गेन छित्वा नरकमकरोस्तीर्णनरकं स्तुतो भूम्या राज्यं। सपदि भगदत्ते तनये गजं चैकं दत्वा निजपुरीम। खलेना खलेनाबद्धानां स्वगतमनसां षोडश पुनः सहस्राणि स्त्रीणामपि च धनराशिं च विपुलं भौमापाहृतकुण्डलं तदधितेर्दातुं प्रयातो दिवं शक्राद्यैर्महितः समं दयितयाद्युस्त्रीषु दत्त ह्रिया हृत्वा कल्पतरुं वृषाभिपतितं चित्वेन्द्रमभ्यागमः तत्तु श्रीमदददोष ईदृश इति व्याख्यातुमेवाकृथाः कल्पद्रुं द्व्यष्टसाहस्रयोषाः स्वीकृत्य प्रत्यगारं विहितबहुवपुर्लालयन् केलिभेदैः आश्चर्य नारदालोकितविधगतिस्तत्र तत्रापि गेहे भूयः सर्वासु कुर्वन् दश दशतनयान् पाहि वातालये सा श्रीकृष्णु विवाहमाडुट నరకాసురుణ్ణి వధించుటాను ఎనిమిది ఒకటో దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ నారాయణ గోవింద ఎనిమిది రెండవ దశకము ఉషాపరిణయము మృగమహారాజు శాప విముక్తి ప్రద్యుమ్ हत्वा रत्या सहाप्तो निजपुरमहरद् रुक्मिकन्यां च धन्यां तत्पुत्रोऽथानिरुद्धो गुणनिधिरवह्रदो रवहद्रोचनां रुक्मिपौत्रीं तत्रोद्वाहे गतस्त्वं न्यवधिमुसलिना रुक्म्यपि द्योतवैरात् बाणस्य सा बलिसुतस्य सहस्रबाहो महिता दुहिता किलोशात्पौत्रमेण स्वप्नेऽनुभूय भगवन् विरहातुरा भूत् योगिन्यतीव कुशला खलु चित्रलेखा तस्या सखी विलिखति तरुणा न शेषान् तत्रा निरुद्धमुषया विदितं निशायाम् आनेष्टयोगबलतो भवतो निकेतात् कन्यापुरे दयितया सुखमारमं तं चैनं कथं च न बबन्धुषि शर्वबन्धौ श्रीनारदोक्त तदुदन्तदुरन्तरोषैः त्वं तस्य शोणितपुरं यदुभिर्न्यरुन्धाः पुरीपालः शैलप्रिय दुहितृनाथोऽस्य भगवान् दु समम् निरुरुधे महाप्राणो बाणो झटिति युयुधानेन यु युयुधे गुहः प्रद्युम्नेन त्वमपि पुरहन्त्रा जघटिषे निरुद्धासे शास्त्रे मुमुहुषितवास्त्रेण गिरिशे द्रुता भूता भीताः प्रमथकुलवीराः प्रमथिताः परा कुसुमशरबाणैश्च सचिवः सकुम्भाण्डो भाण्डं नवमिव बिभिदे चापानां पञ्चशत्या प्रसभमुपगते छिन्नचापे धाणे व्यर्थे या ते समेतो ज्वरपतिरसनैरज्वरित्वज्वरेण स्तुत्वाध दत्वा तव चरितजुषां विज्वरं सज्वरोगात् प्रायोऽन्तज्ञानवन्तोऽपि च बहुतमसा रौद्रचेष्टा हि रौद्राः बाणं नानायुधोऽग्रं पुनरभिपतितं दर्पदोषाद्वितन्वन् निर्लूनाशेषदोषं सपदि बुबुधुषा शङ्करेणोपगीतः तद्वाचाशिष्टबाहु द्वितयमुभयतो निर्भयं तत्प्रियं तं मुक्त्वा तद्दत्तमानो निजपुरमगमः सा निरुद्धः सहोषः मुहुस्तावच्छक्रं वरुणमजयो नन्दहरणे यमं बालानीतौ दवदहनपाने निलसखं विधिं वत्सस्तेये ये बाणस्य समरे विभो विश्वोत्कर्षी तदयमवतारो जयति ते सवपुरधरम् ಮೃಗನ್ ರುಪಂ ತ್ರಿ ದಿವಾಲಪಯನ್ ನಿಜ ಜನೆ ದ್ವಿಜಕ್ತಿಮದಿಶನ್ ಪವನೇಶ್ವರ ಪಾಹಿ ಮಾಂ ಉಷಾಪರಿಣಯ ಮೃಗಮಹಾರಾಜ ಶಾಪ ವಿಮುಕ್ತಿ ಅನು ದಶಕ ಸಮ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಲಕ್ಷ್ಮೀ ನಾರಾಯಣ ಗೋವಿಂದ एपदि मूडो दशकमु पौण्ड्रकवधा बलरामनु प्रतापमु रामेधोकुलगते प्रमदा प्रसक्ते होत अनुपेत यमुना दमाने यमुना दमने मदान्धे स्वैरं समारमति सेवकवादमूढो दूतं ययुङ्क्त तव पौण्ड्रकवासुदेवः नारायणोऽहमवतीर्ण इहास्मि भूमौ धत्से किल त्वमपि मामकलक्षणानि उत्सृज्यतानि शरणं व्रज त्वां दूतो जगाद सकलैर्हसितः सभायां दूतेर्ध यातवति यादवसैनिकैस्त्वं यातो ददर्शित वपुः किल पौण्ड्रकीयम् तापेन वक्षसि कृताङ्कमनल्पमूल्यश्रीकौस्तुभं मकरकुण्डलपीतचेलं कालायसं निजसुदर्शनमस्यतोऽस्य कालानलोत्करकिरेण सुदर्शनेन शीर्षं च कर्तिथ ममर्दिथ चास्यसेनां तन्मित्रकाशिपसिरोऽपि चकर्थ कास्याम् जाड्येन बालकगिरापि किलाहमेव श्रीवासुदेव इति रूढमतिश्चिरं सः सायुध्यमेव भवदैक्यधिया गतोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात् काशीश्वरस्य तनयोध सुदक्षिणाख्यः शर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि बाणरणातिभीतैः भूतैः कथं च नवृतैः सममभ्यमुञ्चत् तालप्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्थमासु विससर्जितः कालचक्रम् भ्यापतत्यमितधाम्नि भवन्महास्त्रे हा हेति विध्रुतवती खलु घोरकृत्या रोषात् सुदक्षिणमदक्षिणचेष्टितं पुप्लोषचक्रमपि काशीपुरी मथाक्षीत् स खलु द्विविधो रक्षो घाते कृतोपकृतिः पुरा तव तु कलया प्तुं तदा खलतां गतः नरकसचिवो देशक्लेशं सृजन्नगरान्तिके झटिति हलिना युध्यन्नद्धा पपाततला हतः साम्बं कौरव्यपुत्री हरणनियमितं सान्त्वनार्थीकुरूणां यातस्तद्वाक्यरोषोद्धृत करिनगरो मोचयामास रामः ते घात्याः पाण्डवेयैरिति यदुपृतनां नामुचस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपते तापशान्त्यैर्निषेवे పౌండ్రక వధ బలరాముని ప్రతాపను ఎనుభది మూడవ దశకము సమాప్తము నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ గోవింద ఎనుభవ దశకము సమంత పంచక యాత్ర कृतवर्म कामसूनो यदुकुलमहिलावृतः सुतीर्थं समुपगतोऽसि समन्तपञ्चकाख्यं बहुधरजनताहिताय तत्र त्वमपि विनिमज्य तीर्थतोऽयं द्विजगणपरिमुक्तवित्तराशिः सममिलथाः कुरुपाण्डवादिमित्रैः तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदित भवदाकृतिप्रकारैः अतिमुमुदे सममन्यभामिनीभिः तदनु च भगवन्निरीक्ष्य गोपानतिकुतुकादुपगम्यमानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधूःसरसं त्वमन्वयासीः सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदां नितं विनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृद्यतरे कुचेऽन्यलैशीः रिपुजनकलहैः पुनः पुनर्मे समुपगतैर्यति विलम्बनाभूत् इति कृतपरिरम्भणे त्वयि द्रागतिविवसा खलु राधिका निलिल्ये। अपगतविरहव्यथास्तदाता रहसि विधाय ददाथ तत्त्वबोधम् परमसुखचिदात्मकोऽगमात्मेत्युदयतु स्फुटमेव चेतसीति सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशः पुरा भवदुद्धवोपदेशैः समभवदमुतः परं तु तासां परमसुखैक्यमयी भवद्विचिन्ता मुनिवरनिवहैस्तवाथ पित्रा दुरितशमाय शुभानि पृच्छ्यमानैः त्वयि सति किमिदं इत्युरुहसितैरपि याजितस्तदासौ सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदुजनमहिता स्त्रिमासमात्रं गरसं पुरेव भेजुः व्यपगमसमये समेत्य राधां दृढमुपगूह्य निरीक्ष्य वीतखेदाम् ಪ್ರಮುಿತ ಹೃದಯ ಪುರಂ ಪ್ರಯ ಪವನಪುರೇ ಸ್ವರ ಪಾಹಿ ಮಾಂಗದೇಭ್ಯ ಸಾಮಂತಪಚಾತ್ರನು ಎಂಬೋ ದಶಕ ಸಮ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ಶ್ರೀಮನ್ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ ನಾರಾಯಣ ನಾರಾಯಣ ಗೋವಿಂದ एनुबदि ऐदो दशकमो युधिष्ठिरिणि राजसूययागमो शिशुपालवध ततो मगधभूभृत चिरनिरोधसंक्लेशितं शताष्टकयुतायुत द्वितयमी स भूमीभृताम् अनाथशरणायते कमपि पूरुषं प्राहिणोत् अयाचत किं भूयसा इयासुरभिमागधं तदनु नारदोदीरितात् युधिष्ठिरमखोद्यमादुभयकार्य पर्याकुलः विरुद्धजयिनोध्वरादुभयसिद्धिरित्युद्धवे शशं सुषिनिजैः समं पुरमियेथ योधिष्ठिरीम् अशेषदयितायुते त्वयि समागते धर्मजो विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियं निरुपमां वहन्नहः भक्तदासायितं भवन्तमयिमागधे प्रहितवान् सभीमार्जुनं गिरिव्रजपुरं गतास्तदनुदेव यूयं त्रयो यया च समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष सह जिष्णुना त्वमपि राजयुध्वा स्थितः अशान्तसमरोद्धतं विटपपाटनासंज्ञया पवनजेन निष्पाटितं विमुच्य नृपतीन्मुदा समनुगृह्य भक्तिं परां दिदेशिथ गतस्पृहानपि च धर्मगुप्त्यै भुवः प्रचकृषि युधिष्ठिरे तदनुराजसूयाध्वरम् प्रसन्नभृतकीभवत् सकलराजकव्याकुलम् त्वमप्ययि जगत्पते द्विजपदावने चकर्थ किमुकथ्यते नृपवरस्य भाग्योन्नतिः ततः सवनकर्मणि प्रवरमग्र्यपूजाविधिं विचार्य सह देववागनुगतः स धर्मात्मजः यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ ततः सपदि चेदिपो मुनिर्नृपेषु तिष्ठत् सभाजयति को जडः पशुपदुर्दुरूढम् वटुम् इति त्वयि स दुर्वचो वितति मुद्वमन्नासनात् उदापतदुधायुधः समपतन्नमुं पाण्डवाः निवार्य निजपक्षगानभिमुखस्य विद्वेषिणः त्वमेव जहृषे शिरो धनुजधारिणा स्वारिणा जनुस्त्रितय लब्धया सततचिन्तया शुद्धधीः त्वया स परमेकता मधृतयोगिनां दुर्लभाम् ततः सुमहिते त्वया क्रतुवरे निरूढे जनो ययो जयति धर्मजो जयति कृष्ण इत्यालपन् कलः स तु सुयोधनो धृतमनः सपत्नः मयार्पितसभामुखे स्थलजलभ्रमादभ्रमेत् तदा हसितमुद्धितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि तावदुजृम्भयन् धराभर सपदि नाम बीजं वपन् ஜனார மரு நிலைய பாஹி மாமயாத் யுதிஷ்டிரணி ராஜசூயாக எண்பது ஐதோ தசகம் சமாப்தமோ நாராயண நாராயண கோவிந்த ஸ்ரீமநாராயண நாராயண கோவிந்த நாராயண நாராயண கோவிந்த லக்ஷ்மி நாராயண நாராயண கோவிந்த ஹரி ஓம்